ॐ अस्य श्रीसेणर्विमोचनं महागणपतिस्तोत्रमन्त्रस्य शुक्राचार्य ऋषिह्रेणविमोचनं महागणपतिर्देवता अनुष्टुप् छन्द ऋणविमोचनं महागणपतिप्रीत्यर्थे जपे विनियोग। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये महागणपति वन्दे मासेतुं महाबलम् एकमेवाद्वितीयं तु नमामि ऋणमुक्तये एकाक्षरं द्वेकदन्तमेकं ब्रह्म सनातनं महाविघ्नहरं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णयज्ञोपवीतं च नमामि ऋणमुक्तये सर्वात्मकं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये एतदृणहरं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः षण्मासाभ्यन्तरे तस्य रणच्छेदो न संशयः सहस्रदशकं कृत्वा रणमुक्तो धनी भवेत् इति रुद्रयामले ऋणमुक्ति श्रीगणेशस्तोत्रं सम्पूर्णम्।